आनो महाग्रमुतमानो अर्ककर्मानक्षन्तमुतमान उक्षितम् आनो देष्पितरम् मोदमातरम् प्रियामानस्तोर्धनवीषः आनस्तोकेतनये मान आयुषिमानो रुद्रभामितोपतीरविश्वन्तो नमसा विधेमते आरात्ते गोघ्नमुतपूर्णशक्ने क्षेत्वीराय सुन्नमस्मे ते अस्तु नक्षाजनो हरिवदेव प्रोक्षिताचन शर्म यच्छत्रिवः स्तुतिस्मृतम् वर्तुवैन्यमानम् निगन्नदीनोपहत्वमुग्रम् राजयुक्ते रुद्रस्तवानो मन्यन्ते अस्मन्निमपन्तु सेनाः परिणो रुद्रस्य हेतुर्वणक्तुवरित्वेषस्य दुर्मतिरघायोः अपस्थिरामदवद्यस्य लक्ष्मीत्वस्तोकाय वनयाय हृदया सुमनाभव अदमे वृक्षाय वन्निताय कत्तिम्नसानाचरविनाकम् विघ्ननादहि इतिर्भगोहित नमस्ते स्तुभगवः यास्ते सहस्रगुं हेतयोन्यस्मन्निमपन्तुः सहस्राणि सहस्रनामाभूस्तवहेतयः तासामीशानो पराचीनामुकाकृति सहस्रसहस्रयोजे रुद्रादिभूम्याः केशवं सहस्रयोजने पतन्वानि जन्मसि चरणवेऽन्तरिक्षे भवादि नीलग्रीवाशितिकण्ठाः सर्वाः नीलग्रीवाशितिकण्ठा दिवगुप्तरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो ऋषिकात्सकवर्धिनः येऽन्येषु विद्यन्ते पात्रेषु यतो जनाः ये पतां प्रतिरक्षयोगभद्राय वृदः भवन्ति श्रद्धावन्तो निषङ्गिणः ये तावन्तश्च भूयापुंसस्य शोर्द्राभितस्थिरे एतापुंसास्मिलोचने वदन्वानन्दसे पृथिव्यां ये यन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमितमस्ते प्रोदकप्राचेर्दक्षिणादशोदे चेदशोद्वास्ते प्रो नमस्ते नामटयन्तु तेयं विष्णो यष्टनोद्वैष्टितं भोजं ते ददामि नमः शिवाय ॐ नमो नारायणाय सर्वं चित्तं भवता जातं जायमानं जगत् सर्वोऽध्येतस्तस्मै रुद्राय नमोऽस्तु रुद्राय प्रचेतसे मे दुष्टमागतव्यसे वशसन्तो गुरुवे सर्वोऽध्येतस्तस्मै सुगन्धिं पुष्टिवर्धनम् मृत्योर्मुक्ष्यमामृता स्वसेनावसेन प्रमोजवतोऽपि ह्यवर्तनं वापिनस्तकृत्यवासाः सत्यं परं ब्रह्म पुरुषं कृष्णो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये मृगापतयं मापतये पशुपतये नमो नमः सद्यो जातं प्रदद्यामि सद्यो जाताय वै नमो नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलक्रमतलाय नमः सर्वभूतकमलाय नमो मनो